रुद्राभिषेकः। ॐ अस्य श्रीरुद्रस्य प्रश्नस्य अनुष्टुप् छन्दः अघोरऋषिः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निक्रतुचरमायामिष्टिकायाग्ं शतरुद्रीय जपाभिषेकयोर्विनियोगः सकलस्य रुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रोऽनुष्टभस्तिस्रः पङ्क्तयः सप्तानुष्टुभो द्वे जगत्यौ श्रीपरमेष्टि ऋषिः श्रीपरमेश्वरप्रीत्यर्थे शतरुद्रीय जपेऽभिषेके च विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढपशुबन्धात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृत्वात्मने करतलकरपुष्टाभ्यां नमः ॐ अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने शिरसे स्वाहा चातुर्मास्यात्मने शिखायैव षट् निरूढपशुबन्धात्मने कवचाय हुं ज्योतिष्ठोमात्मने नेत्रत्रयाय वौ षट् सर्वकृत्वात्मने अस्त्राय फट् ॐ भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् आपातालनभस्थलान्तभुवन ब्रह्माण्डमाविस्फुर ज्योतिस्फाटिकलिङ्गमौळिविलसत् पूर्णेन्दुवान्तामृतैः अस्तोकाप्लुतमेकवारमनिशन् रुद्रानुवाकाञ्जपन् ध्याये दीप्सितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चे शिवं ब्रह्माण्डव्याप्तदेहा भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालः कपर्दाकलितशशिकला श्चण्डकोदण्डहस्ताः त्रक्षा रुद्राक्षभूषा सुललितविभवा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवा नः प्रयच्छन्तु सौख्यं शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णचिदानन्दं सदाशिवमहं भजे। ॐ नमो भगवते रुद्राय। हरः ॐ नमस्ते रुद्रमण्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यां मुतते नमः यात इषु शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृडय याते रुद्रः शिवा तनूरघोरा पापकाशिनी तया नस्तनुवा शन्तमया गिरिशन्दाभिचाकशिः यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे शिवां गिरित्रतां कुरु माहे गुंसिः पुरुषं जगत शिवेन वचसा त्वां गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मगुंसुमना असत अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिषक अहिगुंश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः एचेमागो रुद्रा अभितो दिक्षु श्रिता सहस्रशो वैशागुं हेड इमहे असो यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुपर्योरात्म्योर्जां याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनुस्त्वं सहस्राक्षशतेषु दे निशीर्य शल्यानां मुखा शिवो नः सुमना भव विज्जं धनुः कपर्दिनो विशल्यो बाणवागुं उत अनेशन्नशेषव आभुरस्य निषङ्गदिः याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान्न विश्वतस्त्वमयक्ष्मया परिद्भुज नमस्ते अस्त्वायुधाय नातताय धृष्णवे
उभाभ्यां मुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरुषाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः इति प्रथमोऽनुवाकः। ॐ नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बब्लुषाय विव्याधिने नाम्नां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्रायातताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमः रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्वनां पतये नमः इति द्वितीयोऽनुवाकः। ॐ नमः समानाय निव्याधिन अव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्याणां पतये नमो नमः सृकाविभ्यो जिगागुंसद्भ्यो मुष्णतां पतये नमो नमो असिमद्भ्यो नक्तं चरद्भ्यां प्रकृन्ताणां पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नम इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयश्चद्भ्यो विसृजद्भ्यश्च वो नमो नमो अस्यभ्यो विद्यभ्यश्चो नमो नम आसीनेभ्यः शयानेभ्यश्चो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः इति तृतीयोऽनुवाकः। ॐ नम अव्याधिनीभ्यो विविधन्तिभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः शुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहितृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः इति चतुर्थोऽनुवाकः। ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीडुष्टमाय च शुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे च जिराय च नम शीघ्रियाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नम स्रोतस्याय च द्वीप्याय च इति पञ्चमोऽनुवाकः। ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नम श्लोक्याय च वसान्याय च
नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरुथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च इति षष्ठोऽनुवाकः। ॐ नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिमते च नमस्तीक्ष्णे शवे च आयुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्षाय च वर्षाय च नमो मेध्याय च विद्युत्याय च नमः इद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च इति सप्तमोऽनुवाकः। ॐ नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय च तारकाय च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च इति अष्टमोऽनुवाकः। ॐ नमः हिरण्याय च प्रपथ्याय च नमः किंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गभरेष्ठाय च नमो हृदयाय च निविष्प्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः उर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय च भिघ्नते च नमः अखिदते च प्रखिदते च नमो वाक्कीर्केभ्यो देवानागुंहृदयेभ्यो नमो विक्षिण्केभ्यो देवानागुंहृदयेभ्यो नमः विचिन्वत्केभ्यो देवानागुंहृदयेभ्यो नमः अनिर्हतेभ्यो देवानागुंहृदयेभ्यो नमः अमिवत्केभ्यो देवानागुंहृदयेभ्यः इति नवमोऽनुवाकः। ॐ द्रापे अन्धसस्पते दरिद्रन्नीललोहित येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां किञ्चनाममत या ते रुद्रशिवा तनुःशिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागु रुद्राय तवसे कपर्धिने क्षद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरं मृडानो रुद्रो तनो मयस्कृदिक्षद्वीराय नमसा विधेमते यश्चञ्च योश्च मनुराय जे पिता तदश्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधिः पितरं मोत मातरं प्रियामानस्तनुवः रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः विराण्मानो रुद्रभामितो वधिरः विश्वं तो नमसा विधेमते आराते गोग्न उत पुरुषग्ने क्षद्वीराय सुं नमस्मे ते असु रक्षा च नो अधि च देव बृहदा च नः शर्म यश्च द्विबर्राः श्रुतं गर्तसदं युवानं मृगन्न भीममुपहत्नो मुग्रं मृडाचरित्रे रुद्रस्तमानो अन्यं ते अस्मन्निवपन्तु सेनां परीणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरगायोः अवस्थिरा मगवद्भ्यस्तनुष्व मीढ्वस्तोकायतनयाय मृडय मेढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधं निधाय कृत्तिं वसान आचर
सर्पिनाकं बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुहेतयो नमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि इति दशमोऽनुवाकः। ॐ सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वधन्वाणि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वधन्वाणि तन्मसि नीलग्रीवाश्रितकण्ठाः शर्वा अधक्षमाचराः तेषागुं सहस्रयोजने वधन्वाणि तन्मसि नीलग्रीवाश्रितकण्ठा दिवगुं रुद्रा उपश्रिताः तेषागुं सहस्रयोजने वधन्वाणि तन्मसि ए वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः तेषागुं सहस्रयोजने वधन्वानि तन्मसि ए भूतानामधिपतयो विशिखासक्कपर्दिनः तेषागुं सहस्रयोजने वधन्वानि तन्मसि ए अन्नेषु विविध्यन्ति पात्रेषु पिबदो जनान् तेषागुं सहस्रयोजने वधन्वानि तन्मसि ए पथां पतिरक्षय ऐलभृदाय विधा तेषागुं सहस्रयोजने वधन्वानि तन्मसि ए तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः तेषागुं सहस्रयोजने वधन्वानि तन्मसि य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविथस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ए पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतिचिर दशोदीचिर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यं द्विष्मो यश्च नोद्वेष्टितं वो जम्बे ददामि इत्येकादशोऽनुवाकः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। अथ चमकाध्यायः हरः ॐ अग्नाविष्णु सजोषसे मा वर्धन्तु वाङ्गिरः द्युम्नेर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे अपानः च मे व्यानश्च मे सुश्च मे चित्तं च म आधितं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च मे आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परगुंशिश्च मे शरीराणि च मेति प्रथमोऽनुवाकः। ॐ ज्यैष्ठं च माधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगश्च मे धनं च मे वशश्च मे त्विषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यश्च मे सुगं च मे सुपतं च म वृद्धं च मे वृद्धिश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे इति द्वितीयोऽनुवाकः। ॐ शं च मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वशश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सुश्च मे प्रसुश्च मे सीरं च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे अनामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे अणमित्रं च मे अभयं च मे सुगं च मे शयनं च मे सुषा च मे सुदिनं च मे इति तृतीयोऽनुवाकः। ॐ ऊर्च मे सुनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे
कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्दिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभू च मे प्रभुश्च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे अक्षितिश्च मे कूयवाश्च मे अन्नं च मे क्षुश्च मे बृहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुग्धाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे अणवश्च मे शामाकाश्च मे निवाराश्च मे इति चतुर्थोऽनुवाकः। ॐ अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे अयश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे ग्निश्च म आपश्च मे विरुधश्च म ओषधयश्च मे कृष्णपश्यं च मे कृष्णपश्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एमश्च म इतिश्च मे गतिश्च मे इति पञ्चमोऽनुवाकः। ॐ अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविताश्च म इन्द्रश्च मे सरस्वतीश्च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे इति षष्ठोऽनुवाकः। ॐ अग्निश्च मे रश्मिश्च मे अदाभ्यश्च मे अधिपतिश्च म उपागुंशुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थि च म आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मेतिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्निवतश्च मे हारियोजनश्च मे इति सप्तमोऽनुवाकः। ॐ इद्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्ण्याश्च मे सृचश्च मे चमसाश्च मे ग्रावणश्च मे स्वरवश्च म उपर्वाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे पुतभृश्च मे आधवनीयश्च म अग्निर्धं च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे अवभृतश्च मे स्वगाकारश्च मे इति अष्टमोऽनुवाकः। ॐ अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे अदितिश्च मे दीतिश्च मे द्यौश्च मे शक्वरिरङ्गुलयो दिशश्च मे यज्ञेन कल्पतां मृक् च मे सां च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च म ऋतुश्च मे व्रतं च मे अहोरात्रयो वृष्टा बृहद्रथन्तरे च मे यज्ञेन कल्पेताम् इति नवमोऽनुवाकः। ॐ गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रवी च मे दित्यवाच्च मे दित्यो हि च मे पञ्चाविश्च मे पञ्चावि च मे त्रिवत्सश्च मे त्रिवत्सा च मे तूर्यवाच्च मे तुर्यो हि च मे पष्टवाच्च मे पष्टो हि च म उक्षा च मे वशा च म वृषभश्च मे वेहञ्च मे अनड्वाञ्च मे धेनुश्च म आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां गुंस्त्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतां मात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् इति दशमोऽनुवाकः।
ॐ एकाच मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च पीजश्च क्रतुश्च सुवश्च मूर्धा च व्यश्नीयन् शान्त्यायन् शान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च इत्येकादशोऽनुवाकः। ॐ ईडादेव कुर्मणुर्यज्ञनिर्बृहस्पतिरुक्थामदानि शंसि षद्विश्वे देवाः सुप्तवाचः पृथिवी मातर्मा माहे गुंसिर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतिं देवेभ्यो वाचमुद्यासगुंशुश्रुषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्तिः इति चमकाध्यायः। अथ पुरुषसुक्तेन महाभिषेकः। ॐ सहस्रशीर्षः पुरुषः सहस्राक्ष सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुंश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत शासनान् शने अभि तस्माद् विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इद्म शरद्धविः सप्तास्यासनपरिधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञं तन्वानः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वभूतः संवृतं पृषदाज्यं पशुगुंस्तागुंश्चक्रे वायव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो जज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यदधु कतिदा व्यकल्पयन्न मुखं किमस्य कौ बाहु काऊरुपादावुश्चेते ब्राह्मणोऽस्य मुखमासित बाहुराजन्यकृतः कुरु तदस्य यद्वैषः पद्म्यागुशूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोदौ समवर्तत पद्म्यां भूमिर्दिशस्तोत्रात् तथा लोकागु अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते धाता पुरस्तादमुदा जहार शक्रप्रविद्वान् प्रदिशस्य तस्रः तमेवं विद्वान् मृतय भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतपृथ्वैरसाश्च विश्वकर्मणः समवर्तदादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्ने
वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेव विद्वान् मृतय भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरां परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्म्यं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे हृष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं मणिषाण अमुं मणिषाण सर्वं मणिषाण ॐ तस्यं योरावृणीमहे गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातुं भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे हरं भूर्भुवः स्वः ॐ सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा द्विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः ब्रह्मशान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि ॐ शान्ति शान्ति शान्तिः ॐ निधनपतये नमः निधनपतान्तिकाय नमः ॐ ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः ॐ हिरण्याय नमः हिरण्यलिङ्गाय नमः ॐ दिव्याय नमः दिव्यलिङ्गाय नमः ॐ भवाय नमः भवलिङ्गाय नमः ॐ शर्वाय नमः शर्वलिङ्गाय नमः ॐ शिवाय नमः शिवलिङ्गाय नमः ॐ ज्योत्साय नमः ज्योतिर्लिङ्गाय नमः ॐ आत्माय नमः आत्मलिङ्गाय नमः ॐ परमाय नमः परमलिङ्गाय नमः ॐ एतत् सोमस्य सूर्यस्य सर्वलिङ्गं स्थापयति पाणिमन्त्रं पवित्रम् ॐ शान्ति शान्ति शान्तिः।